आचार्यमतपाथूधौ बालानपि निरीक्षतां धीमतां कोऽपि गोपालभूतः कोतैवास्तु नः। पूर्वेद्युः अभिहितान्वयवादस्य परिचयः अस्माभिः कृतः। पदार्थाः एव वाक्यार्थं बोधयन्ति इत्यपि च दृष्टम्। अन्विताभिधानवादस्यापि आरम्भो जातः। अन्विताभिधानवादिनां मते शब्दः शक्त्यैव वाक्यार्थम् अवगमयति, यतोहि व्युत्पत्ति समये शक्तिग्रह काले अन्वितानाम् एव पदार्थानां वाच्यत्वेन ग्रहणं कृतमासीत्। अतः तयैव रीत्या अग्रेपि शाब्दबोधकाले अपि सर्वत्र अन्विताभिधानम् एव भवति शब्दैः। अन्वयश्च तत्र वाच्यः एव वर्तते, शब्दस्यैव विषयः इत्यादिकं तैः प्रस्तुतम्। पदार्थैः यदि शाब्दबोधः कार्यते, अन्वयबोधः कार्यते इति यदि अभिहितान्वयवादः प्रस्तूयते, तर्हि तत्र तैः दोषः अपि एकः उद्भावितः। प्रमाणान्तरेण यदा अर्थप्रतिपत्तिः भवति तदा तस्यापि अर्थस्य, यतोहि पदार्थाः एव भवन्मते शाब्दबोधस्य जनकाः इति कृत्वा प्रमाणान्तरेण उपस्थितोऽपि अर्थः शाब्दबोधस्य विषयः भवेत्, तस्यापि शाब्दबोधे भानं स्यात् इति एकः आक्षेपोऽपि कृतः आसीत्। अधुना तदिदं गुरुमतं गौरवादेव हेयम् इत्यारभ्य अभिहितान्वयवादिनः अन्विताभिधानवादं दूषयन्ति। तत्र प्रथमतः अन्विते इतरान्विते एव शक्तिः इति यः पक्षः अस्ति तस्यैव सामान्यतः दूषणम् अभिधीयते। तदिदं गुरुमतं गौरवादेव हेयम्। अस्मिन् मते शक्तिकल्पनायां गौरवं किञ्चित् प्रदर्श्यते। किमस्ति तत्? अस्मन्मते हि पदार्थानां स्मृतिसिद्धत्वात् वाक्यार्थस्यापि लक्षणासिद्धत्वात् शक्त्यन्तरकल्पनैव नास्ति इति पदेषु शक्तिकल्पना प्रस्तावे एव भवतां गौरवम् आयातम्। कुत्र गौरवं प्रदर्श्यते इत्युक्तौ अस्मन्मते इत्यनेन अभिहितान्वयवादिनः तन्मते कथमस्ति? पदैः नाम वर्णैः स्मृतैः पदार्थाः स्मार्यन्ते। स्मृताः पदार्थाः वाक्यार्थं लक्षयन्ति, लक्षणया बोधयन्ति। तर्हि वाक्यार्थविषये पदानाम् अतिरिक्तशक्तिकल्पनं नास्ति। अर्थोपस्थित्यर्थं पदार्थविषये शक्तिः एका अस्ति एव, परन्तु अन्वयांशेऽपि शक्तिः इति यत् तैः उच्यते तत् गुरुभूतम्, शक्त्यन्तरकल्पनैव नास्ति। अत्र लक्षणासिद्धत्वात् इत्यत्र प्रायः लक्षणापदेन अस्माभिः एकः कश्चन शक्यः अर्थो भवति। तस्य शक्यार्थस्य सम्बन्धी लक्ष्यार्थः। एवं रीत्या पदस्य व्यापारः दृष्टः। पदस्य एकः स्वशक्यार्थः, तत्सम्बन्धी च अपरः लक्ष्यार्थः भवति इति सामान्यतः लक्षणास्थले दृष्टम्। अत्र पदार्थाः लक्षयन्ति, लक्षणया बोधयन्ति इत्यत्र किं तात्पर्यमस्ति इति किञ्चित् द्रष्टव्यम्। तत्र अस्मिन् मते पदार्थाः अनुभावकाः भवन्ति अर्थस्य, इतरस्य अर्थस्य। तत्र शाब्दबोधे यः संसर्गांशो भासते तादृशसंसर्गांशेन अस्य सम्बन्धः अस्ति पदार्थस्य, यः पदेन अत्र उपस्थापितः तस्य। स च अर्थः अर्थान्तरम् अन्वययुतम् अर्थान्तरं बोधयति। तत्र तेन अर्थेन सह अस्य प्रत्यायकत्वसम्बन्धः, नाम अयम् अर्थः पदार्थः शब्देन स्मारितः अर्थान्तरं बोधयति। स च शक्त्या बोधयति। तत्र अर्थान्तर अनुभवजनकत्वम् अस्मिन् वर्तते। कार्यानुकूला शक्तिः अत्र या स्वीक्रियते, अत्र किं कार्यम् इत्युक्तौ अनुभव एव कार्यम्। अतः अनुभावकत्वम् अस्मिन् पदार्थे वर्तते।
सैव तस्य तस्य च पदार्थस्य शक्यत्वात् तादृशशक्यपदार्थेन सह सम्बन्धितत्वात् संसर्गस्य संसर्गः लक्षणया बोध्यते इति व्यवहारः क्रियते, न तु पदार्थस्य कश्चन पुनः एकः वाच्यार्थः प्रसिद्धः तत्सम्बन्धिनं संसर्गं बोधयति इति नार्थः। संसर्गस्य वाच्यपदार्थेन सह एव सम्बन्धः वर्तते। तर्हि इयं रीतिः कथम् इत्युक्तौ सामान्यविशेषभावः तैः पूर्वं प्रदर्शितः। यथा एकः प्रवाहरूपः वाच्यः अनुपपन्नो भवति अन्वयांशे वा तात्पर्यांशे वा, तदुत्तरं तस्य सम्बन्धिनम् अर्थान्तरं सः उपस्थापयति। तद्वदेव अत्र सामान्यरूपः वाच्यः सम्बन्धिनं संसर्गम् अवगमयति इति कृत्वा लक्षणया बोध्यते इति व्यवहारः क्रियते। एतावान् अंशः विशिष्य अत्र अवधेयः अस्ति। एवञ्च अनन्यलभ्यशब्दार्थः इति न्यायेन यदि पदार्थाः एव वाक्यार्थरूपं संसर्गम् अवगमयितुं समर्थाश्चेत् अतिरिक्तशक्तिः तदंशे संसर्गांशे शक्तिकल्पना कर्तव्या भवति इत्येव गौरवम्। तदेव अत्र उक्तं शक्त्यन्तरकल्पनैव नास्ति इति पदेषु शक्तिकल्पना प्रस्तावे एव भवतां गौरवम् आयातम्। पदेषु संसर्गांश बोधकत्वशक्तिः इत्येव गौरवम्। किंच इदानीं दूषणान्तरं तत्र अभिधीयते। एकं तु शक्तिकल्पना कृतं गौरवम्, अपरं किं? किंच पदशक्तितः पदार्थशक्तिरेव लघीयसी। पदार्थशक्तिः इत्यत्र किं तात्पर्यं? पदशक्तितः पदार्थशक्तिः इत्युक्तौ पदेन संसर्गबोधः कार्यते इत्येव तत्र शक्तिकल्पनायां तैः स्वीक्रियते। तर्हि पदे शक्तिः पदे शक्तिं स्वीकुर्वन्ति। तदपेक्षया पदार्थे संसर्गबोधकत्वशक्तिकल्पनायां लाघवम् अस्ति। किमिदं लाघवं कीदृशम् इति अग्रे प्रतिपादयन्ति। तदा खलु यदा शब्दे शक्तिः स्वीक्रियते तदा गमनरूपस्य एकस्यैव अर्थस्य अन्वयबोधकता अर्थशक्तिविषये, नाम पदार्थः यदा संसर्गस्य बोधकः तदा कथं लाघवमिति आदौ उच्यते। तदा खलु गमनरूपस्यैव एकस्यैव अर्थस्य अन्वयबोधकत्वे कल्पिते गमनपर्यायाणाम् अन्येषाम् अपि अन्वयः सिद्ध्यति। एकं वाक्यं तत्र चैत्रः गच्छति, चैत्रः व्रजति, चैत्रः एति इत्यादि समानार्थक पदान्तराणां प्रयोगः अस्मिन् वाक्ये दृश्यते। यदि अर्थः एव संसर्गबोधकः, पदार्थः एव संसर्गबोधकः इति उच्यते चेत् येन केनापि पदेन गमनस्य उपस्थितिः भवतु, सः गमनरूपः अर्थः सामान्यतया अत्र पदेन स्मारितः स्वविशेषम् अवगमयति। सः येन केनापि पदेन उपस्थितो भवतु इति एकस्यैव अर्थस्य अन्वयबोधकत्वं कल्पनीयं भवति इति लाघवम्। यदा पदशक्तिः स्वीक्रियते, पदे शक्तिः स्वीक्रियते अन्वयबोधिका, तदा कः क्लेशः इत्युक्तौ पदशक्तौ तु गमनार्थानाम् अनन्तानां पदानां शक्तिः कल्पनीया इति महागौरवम्। यदा पदे एव अन्वयबोधकशक्तिः इति स्वीक्रियते तदा गच्छति इत्यत्र पृथक् शक्तिः, व्रजति इत्यत्र पृथक् शक्तिः इत्यादि तत्तत् पर्यायेषु सर्वत्र, यतोहि केवलम् अर्थः न तत्र बोधकः, संसर्गः पदेन बोध्यते, तर्हि पदे अवश्यं तत्र शक्तिः अंगीकार्या। अर्थबोधस्तु तेनापि पदेन जायते, अर्थबोधानुकूलशक्तिः पदार्थे च नास्ति। तर्हि अन्विते पदार्थे अन्वित पदार्थस्य बोधार्थं तत्तत् पदे एव शक्तिः वक्तव्या। तर्हि गौरवम् आयाति। सर्वत्रैव एवम्। पदशक्तौ तु गमनार्थानाम् अनन्तानां पदानां शक्तिः कल्पनीया इति महागौरवम्। इदमेकं दूषणमुच्यते।
अपरमपि अस्ति अग्रे एकवाक्ये च सर्वपदैः प्रत्येकम् इतरान्वित स्वार्थे बोध्यमाने पदे पदे वाक्यार्थ प्रत्ययोपि बलाद् आपन्नः इति कष्टतरम् एतत्। तन्मध्ये कथमुच्यते? गाम् आनय इत्यत्र गोपदम् आनयनान्वित गोः वाचकम् आनयनं तत्र आकांक्षायोग्यता सन्निधिबलात् गोकर्मक आनयन विषयकमेव वर्तते। तर्हि यः वाक्यार्थे अवबुध्यमानः संसर्गांशः वाक्यघटकीभूत इतरपदार्थैः तत्र वाक्ये यानि पदानि तैः ये अर्थाः उपस्थापिताः तैः सह अन्वयांशः एव वाक्येन वाक्यार्थे बुध्यते। तर्हि सः एकेनापि पदेन अवबुध्यते अत्र, यतोहि अन्विते एव शक्तिः। तर्हि अन्वितमेव अर्थं सः उपस्थापयति। यदा इतरान्वितम् उपस्थापयति इतरच्च अस्मिन् वाक्ये समभिव्याहृतं यत् पदं तादृशपदेन उपस्थाप्यः एव अर्थः। तर्हि तेन एव अन्वितस्य अर्थस्य अनेन पदेन उपस्थितिः कार्यते। तावता तस्य शाब्दबोधे यः अतिरिक्तः अंशः भासते सः लब्धः। तर्हि प्रत्येकेन पदेन तादृशः अन्वितः अर्थः बोध्यते इति प्रतिपदं वाक्यार्थबोधापत्तिः अतिरिक्तदूषणतया। एवञ्च शक्तिकल्पना इत्येकं गौरवम्, अतिरिक्तशक्तिकल्पना अन्वयांशे कर्तव्या भवति इत्येकं गौरवम्, तदुत्तरम् अनेकशक्तिकल्पना अपि कर्तव्या, पर्यायाणां पदानां कर्तव्या वर्तते इत्यपि एकं दूषणम्। इदञ्च अपरं दूषणम् उच्यते प्रतिपदं वाक्यार्थबोधापत्तिः। अपरमपि एकं दूषणमत्र भवति, यदा प्रत्येकेन पदेन एकः वाक्यार्थः बोध्यते, इतरान्वितस्वार्थः बोध्यते, तदा विशेष्यविशेषणभावः भिन्नो भवति। गोपदम् इतरपदार्थनिरूपित अथवा इतरपदार्थ अन्वितं स्वार्थं बोधयति विशेष्यतया। एवमेव आनयपदम् आनयनान् गोकर्मकम् आनयनं बोधयति। तर्हि उभयत्र विशेष्यभेदः वर्तते। तस्मात् वाक्यभेदोऽपि पदे पदे जायमानः भवति। अयमपि एकः दोषः अन्विताभिधानवादे यत्र प्रस्तूयते। एवञ्च वाक्यभेदः, प्रतिपदं वाक्यार्थबोधः इत्यादि अनेकदूषणानि सन्ति। इदानीं तैः अन्विताभिधानवादिभिः अभिहितान्वयवादे यत् दूषणमेकम् उक्तं, यत् यदि पदार्थानामेव बोधकत्वम् अङ्गीक्रियते तर्हि प्रमाणान्तरोपस्थापितेनापि अर्थेन तस्यापि शाब्दबोधे भानं स्यात् खलु। अतः तस्य वारणम् इतः परम् अभिधीयते। यत्तु पदार्थानाम् अन्वयबोधकत्वे प्रमाणान्तरप्रतिपन्नानाम् अपि अन्वयः स्यात् इत्युक्तम् इति यद् दूषणं पूर्वम् उक्तं तस्य वारणम् इदानीम् अभिधीयते। तत्र ब्रूमः। किं समाधानं तस्य? भवतामपि गां बधान इत्युक्ते विगलितरशनः बन्धनापेक्षोऽपि दृश्यमानस्तुरगः बन्धेन कथं नान्वयं भजते? किम् आपाद्यते अत्र? भवता इतरान्विते शक्तिः अङ्गीक्रियते। तर्हि यदा गां बधान इति वाक्यं प्रयुक्तं तत्र गोकर्मकम् आनयनम् एवम् आनयनान्विता गौः प्रतीयते। परन्तु भवन्मते शक्त्यवधारणकाले इतरान्विते शक्तिः इति रीत्या आनयनेन यद्यत् सम्बद्धं भवितुम् अर्हति सर्वत्र, अथवा गां बधान इत्यत्र बन्धनेपि इयमेव स्थितिः, बन्धनेन तादृशबन्धक्रियायां यद्यत् अन्वेतुं शक्नोति तस्य सर्वस्य इतरपदेन उपलक्षणं कृतमतः तत् सर्वमपि अत्र अवबुद्धं वर्तते। इदानीं तस्मिन्नेव स्थले एकः अश्वः अस्ति यस्य तत्र बन्धनरज्जुः मुक्ता वर्तते। तर्हि सोऽपि बन्धनसापेक्षः अपेक्षितं, तस्यापि बन्धनम् अपेक्षितं। वाक्यञ्च अत्र प्रयुक्तं वर्तते, तत्र बन्धनम् उपस्थितम्। इदञ्च बन्धनं यथा गोकर्मकं भवति
तद्वदेव अश्वकर्मकमपि भवति भवन्मते। अश्वकर्मकमपि बन्धनमत्र भवितुमर्हति, यतोहि इतरान्विते शक्तिः इतरश्च पदार्थः अत्र अश्वः वर्तते। तर्हि विगलितरशनः बन्धनापेक्षः तुरगः बन्धेन कथं नान्वयं भजते। अतः तस्यापि यथा भवद्भिः आपादितं तद्वदेव भवन्मतेऽपि आपद्यते। यदि इतरप्रमाणेन प्रमाणान्तरेण उपस्थितः अर्थः स च भवन्मते अत्र अन्वेतुं योग्यः, यतोहि सः अन्विते एव शक्तिः इति भवता उच्यते। तर्हि अवश्यं तस्य अन्वयः भवतां स्यात्, भवतामपि स्यात्। तदा तस्य उत्तरमपि वर्तते। तत्र खलु अश्वस्य शब्दप्रतिपन्नत्वाभावात् अनन्वयः इति बलात् वक्तव्यम्। अस्य एवं वारणं कर्तुं शक्यते यत् यद्यपि अस्माभिः इतरान्विते शक्तिः अङ्गीक्रियते, परन्तु यदा नाम एकं वाक्यं प्रयुज्यते तदा इतरतिथि उपलक्षणमेव वर्तते। अतः सर्वाण्यपि अर्थानि यानि यानि योग्यानि तानि सर्वाणि न तत्र इतरत्पदेन भासन्ते विशेषणतया, अपि तु अस्मिन् वाक्ये आकाङ्क्षा योग्यता सन्निधिभिः ये अर्थाः पदैः अभिहिताः उपस्थिताः वर्तन्ते तेषां पदोपस्थाप्यानाम् एव विशेषणत्वेन अन्वयः अस्ति। तर्हि अश्वरूपः अर्थः अस्मिन् वाक्ये नास्ति। गां वधान इति पदद्वयमेव वर्तते, अश्ववाचकं पदमत्र नास्ति। तर्हि अश्वस्य उपस्थापकम् अत्र पदं नास्ति इति कृत्वा अश्वः पदोपस्थाप्यो नास्ति, अतः तस्य अन्वयो न भवति। तर्हि यथा भवता वारणमुच्यते तद्वदेव अभिहितान्वयवादिनां मते अपि, नाम यत्र पदार्थाः संसर्गं बोधयन्ति इति मते अपि पदार्थाः कीदृशपदार्थाः अन्वयं बोधयन्ति इत्युक्तौ पदोपस्थाप्याः एव पदार्थाः अन्वयं बोधयन्ति। तर्हि यद्यपि तत्र प्रमाणान्तरेण चक्षुरादिना अर्थान्तरस्य उपस्थितिः वर्तते, परन्तु सा उपस्थितिः पदजन्या नास्ति। अतएव तत्र तावत् पदैर्ज्ञातैः इत्यत्र अभिहितैः पदैः एव अन्वयः इति स्वीक्रियते, अन्वयः बोध्यते इति स्वीक्रियते। तर्हि अभिहितम् अर्थान्तरं नास्ति, प्रमाणान्तरेण प्रतिपन्नं वर्तते, तस्मात् तस्य शाब्दबोधे भानं न भवति। तत्र खलु अश्वस्य शब्दप्रतिपन्नत्वाभावात् अनन्वयः इति बलात् वक्तव्यं भवद्भिः। तथा च तद्वदेव प्रमाणान्तरप्रतिपन्नानाम् अपि शब्दप्रतिपन्नत्वाभावात् एव अनन्वयः सिद्धः। प्रमाणान्तरेण उपस्थापितः अर्थः शब्दप्रतिपन्नो न भवति, शब्दोपस्थापितो न भवति इति कृत्वा तस्य अन्वयः नास्ति, सिद्धः इति तत्रापि न अस्माकं किञ्चित् अधिकं कल्पनीयम्। अतः वयं यदा पदार्थः पदार्थसंसर्गं बोधयति, वाक्यार्थं बोधयति इति वदामः, तदापि तदर्थं तस्याः प्रक्रियायाः कृते इतरस्य प्रमाणान्तरेण प्रतिपन्नस्य अर्थस्य वारणाय अस्माभिः न किमपि अतिरिक्तं कल्पनीयम्। इदं भवतामपि अपेक्षते, अस्माकमपि अपेक्षते पदोपस्थाप्यत्वमेव अर्थस्य। अतः भवन्मते तु अधिकं गौरवं वर्तते अन्वयांशेऽपि शक्तिकल्पनं, नानाशक्तिकल्पनादिकं। तत्रापि न अस्माकं किञ्चित् अधिकं कल्पनीयं। तस्मात् अस्मत् उक्तः एव अन्वयप्रकारो लघीयान् लघीयान् वर्तते, अतिरिक्तशक्तिकल्पना नास्ति। इदं कथमेते नाम कथमत्र अभिहितान्वयवादे इदं निश्चयेन वक्तुं शक्यते यत् क्वापि पदानां साक्षात् शाब्दबोधजनकत्वं नास्त्येव। पदानि अर्थोपस्थितिद्वारैव शाब्दबोधं जनयन्ति। तर्हि पदार्थस्तु मध्ये अपेक्षते एव, स्मर्यमाणः अभिधीयमानो वा पदार्थः मध्ये अपेक्षते। अन्यच्च शाब्दबोधस्य अव्यवहित प्राक् पदार्थोपस्थितिः एव वर्तते, न तु पदज्ञानम्। तस्मादपि व्यवहितत्वात् अपि पदार्थस्यैव पदार्थस्मरणस्यैव तत्र शाब्दबोधजनकत्वं व्यापारः, शाब्दबोधे व्यापारः स्वीकर्तव्यः।
एवमपि कदाचित् भवति पदानि विस्मृतान्यपि अर्थानां स्मरणम् अस्ति चेदपि शाब्दबोधः जायते। तस्मात् बहु दीर्घं वाक्यं भवति चेत् अथवा क्वचित् व्याख्यानादिकं श्रूयते चेत् तत्र यानि पदानि तत्र श्रुतानि न तानि सर्वाणि अस्माभिः स्मर्यन्ते, परन्तु सः यः अर्थः तत्र अस्माभिः प्रतिपन्नः सः अर्थः अवश्यं स्मर्यते। एवञ्च अर्थः एव पश्चात् शाब्दबोधस्य कृते कारणं भवति इत्यपि दृश्यते सर्वत्र। अतः पदार्थस्यैव शाब्दबोधजनकत्वं शाब्दबोधे कारणत्वम् अवश्यं स्वीकर्तव्यं। सा च रीतिः अस्माभिः दृष्टा। इतः परम् अन्यानि यानि आवश्यकांशानि वर्तन्ते तद्विषये विचारः क्रियते। अत्राकाङ्क्षा च योग्यत्वं सन्निधिश्चेति तत्त्रयं वाक्यार्थावगमे सर्वैः कारणत्वेन कल्प्यते। इदं सर्वेषां कृते आवश्यकं वर्तते। आकाङ्क्षा, योग्यता, सन्निधिः। तत्र लक्षणान्यपि प्रायः समानानि। तर्हि वाक्यार्थावगमे सर्वैः कारणत्वेन कल्प्यते। उदाहरणं प्रदर्श्यते। गौरश्वः पुरुषो हस्तीत्याकाङ्क्षा रहितेष्विह अन्वयादर्शनात् तावत् आकाङ्क्षा परिगृह्यते। आकाङ्क्षायाः अत्र कारणत्वं कथम् इत्युक्तौ गौः अश्वः पुरुषः इति यद्यपि तत्र अर्थः तेषां शक्तिग्रहो वर्तते, तथापि तेभ्यः उपस्थिताः ये अर्थाः सन्ति तेषाम् अर्थानां परस्परम् आकाङ्क्षा नास्ति। अतः ते अन्वयं न प्राप्नुवन्ति। आकाङ्क्षारहितत्वादेव अन्वय अदर्शनात् तावद् आकाङ्क्षा परिगृह्यते। एवञ्च यादृशं शब्दं श्रुत्वा शब्दद्वयं श्रुत्वा वाक्यार्थपरिपूर्तिः भवति तादृशानां पदानां तत्र प्रकृतिप्रत्ययोरपि परस्परम् अर्थावबोधे आकाङ्क्षा वर्तते। एवं पदानामपि क्रियाकारकपदानामपि सैव स्थितिः वर्तते। अतः तादृशानां पदानां यदा वाक्ये सङ्घटनं भवति तदुत्तरमेव तस्य वाक्यस्य अर्थप्रत्यायकत्वं शाब्दबोधजनकत्वं दृष्टम्। अतः आकाङ्क्षा एकं कारणम्। अपरम् अग्निना सिञ्चतीत्यादौ अयोग्यानाम् अनन्वयात् इदमपि वर्तते। इदमपि प्रसिद्धमेव वर्तते। सेचनक्रिया या अस्ति सा अग्निरूपेण द्रव्येण भवितुं नार्हति। अतः तस्य तत्र करणत्वं न सम्भवति। एवञ्च यद्यपि तत्र पदेन उपस्थापितः सः अर्थः, परन्तु स च तथा आकाङ्क्षित नाम विभक्त्यादिरीत्या तस्य इदमपि वर्तते। आकाङ्क्षापूरकत्वमपि दृष्टं, परन्तु योग्यत्वं तत्र नास्ति। अतः तादृश अर्थबोधः न जायते। तर्हि योग्यतापि कारणम्। अर्थाबाधो योग्यता इति समानमेव। अग्निना सिञ्चति इत्यादौ अयोग्यानाम् अनन्वयात् योग्यतापि परिग्राह्या नाम कारणत्वेन स्वीकर्तव्या। सन्निधिस्त्वथ कथ्यते। इतः परं तस्य कृते पद्यं नास्ति, गद्येनैव सन्निधाने तत्र कश्चन विशेषः अस्ति इति कृत्वा तस्य अभिधानं क्रियते। सामान्यतः शब्दैः सन्निहितत्वेन बोधितत्वं हि पदार्थानां सन्निधिः इत्युच्यते। शब्दैः यदा पदार्थानाम् उपस्थितिः भवति तदा एव पदार्थानां सान्निध्यम् अर्थतो नास्ति। एवं तादृशं सान्निध्यम् अत्र कारणं न, अपि तु उपस्थितिः। उपस्थितौ एव तेषां सान्निध्यं। सापि कीदृशी? शब्दैः। एवञ्च शब्दैः सन्निहितत्वेन बोधः। एतद्वयं शब्दैः बोधः, सन्निहितत्वेन बोधः, एतद्वयं दृष्टं। बोधितत्वं हि पदार्थानां सन्निधिः इति उच्यते। अतः सन्निहितत्वाभावात् शब्दबोधितत्वाभावाच्च द्वेधा सन्निध्यभावो भवति। सन्निहितः अर्थः, परन्तु सः न शब्दबोधितः इति कृत्वा ताद् असन्निधानम् एकम्। सन्निहितः नाम पदार्थेन बोधितः, पदेन न बोधितः इति कृत्वापि तस्य इदं क्रियते, असन्निधानमिति उच्यते। एवञ्च सन्निहितत्वाभावः
कालान्तरे प्रयुक्तश्चेत् तथा अग्रे उदाहरणमस्ति तस्य सन्निहितत्वाभावात् शब्दबोधितत्वाभावाच्च द्वेधा सन्निध्यभावो भवति। तत्र प्रथमस्य उदाहरणं तत्र भिन्नकालोच्चारितयोः गाम् आनय इति पदयोः इदं प्रहरे प्रहरे असहोच्चारितानि इत्यादिना अस्माभिः ज्ञायते। भिन्नकालोच्चरितयोः पदानि तथा प्रयुक्तानि तर्हि पदयोः सन्निहितत्वाभावात् पदसन्निधानं नास्ति इति कृत्वा तदुपस्थापित अर्थसन्निधानं नास्ति। सन्निहितत्वाभावात् अनन्वयः। गां बधान इत्यत्र बन्धनापेक्षस्य दृश्यमानस्य अश्वस्य शब्दबोधितत्वाभावात् एव अनन्वयः। अपरं स्थलं किं वर्तते? यद्यपि अश्वः तत्र प्रमाणान्तरेण उपस्थापितः वर्तते, तादृशं सान्निध्यं तत्र बुद्धिगतं वर्तते, परन्तु तस्य अश्वस्य शब्दबोधितत्वाभावात् नाम तद्यत् सन्निधानं वर्तते, सा या उपस्थितिः वर्तते, सा पदजन्या नास्ति इति कृत्वा तत्र सन्निधानाभावः स्वीकर्तव्यः। गां बधान इत्यत्र बन्धनापेक्षस्य दृश्यमानस्य अश्वस्य शब्दबोधितत्वाभावात् एव अनन्वयः। अतः शब्दप्रतिपन्नानाम् एव अन्वयः इति नियमः सिद्धः। एवञ्च पदार्थाः तैः यः आक्षेपः कृतः तस्य विषये एव इदमुच्यते, शब्दप्रतिपन्नानाम् एव अन्वयः। एवं व्यवहारे अपि दृष्टं वर्तते। अन्वयः इति नियमः सिद्धः। गुरुस्तु बुद्धिसन्निधिमात्रम् एव सन्निधिं मन्यते न तु शाब्दसन्निधिम्। तन्मते नाम इदमपि प्राभाकरमते एव उच्यमानमस्ति। तत्र बुद्धिसन्निधिमात्रम् अर्थात् अर्थोपस्थितिः अस्ति चेत् तस्य शाब्दबोधे भानं भवति। तस्य उदाहरणम् अध्याहारविषये इदं कथ्यमानं वर्तते। बुद्धिसन्निधिमात्रम् एव सन्निधिं मन्यते न तु शाब्दसन्निधिं। तदा किं भवति? सोऽपि गां बधान इत्यत्र यदि केवलं बुद्धिसन्निधिमात्रम् उच्यते तर्हि भवन्मतेऽपि गां बधान इत्यत्र बुद्धिसन्निधिः अश्वस्य अस्ति। बुद्धिसन्निधिः इत्यस्य तात्पर्यं वर्तते केनचित् प्रमाणेन तस्य उपस्थितिः, स्मरणं वा भवतु, दृश्यमानत्वं वा भवतु, तर्हि उपस्थितिः वर्तते। तावता तस्य शाब्दबोधे भानं भवति वा? न। भवतापि इदमेव वक्तव्यम् अस्मिन् स्थले यत् तद्वाचकं पदं तत्र न श्रुतम्, अतः सा या उपस्थितिः सा न शाब्दी वर्तते। अतः भवतापि तथैव वारणं कर्तव्यम्। सोऽपि गां बधान इत्यत्र अश्वस्य अन्वयं वारयितुम् अशक्नुवन् शाब्दानाम् एव अन्वयः इति अकामेनापि अनुमंस्यते इति प्रागुक्तम्। तर्हि तैरपि तथैव वारणं तस्य कर्तव्यम्। इदानीं तस्य अन्या रीतिः आनीयते तैः। ननु तत्र वाक्यस्य अश्वं प्रति तात्पर्याभावात् एव तस्य अनन्वयो अस्तु न शाब्दत्वाभावात्। एवमपि अस्य वारणं कर्तुं शक्यते। वक्तुः अभिप्रायः अस्ति गोः बन्धने एव, तर्हि तात्पर्यमेव नास्ति अश्वविषये, अभिप्राय एव नास्ति, तर्हि अभिप्रायाभावात् अश्वस्य बन्धनं नास्ति। अनयापि रीत्या वारणं भवति। मैवम् एवं कः दोषः अस्ति अत्र? तथा सति अग्निना सिञ्चेत् इत्यादावपि तात्पर्याभावात् एव अनन्वयः इति योग्यत्वादीनाम् अपि अपरिग्रहप्रसङ्गात्। क्लेशः कः भवति? यदि एतादृशस्थले सर्वत्र तात्पर्यस्य कारणत्वम् उच्यते, तद्विषयकं तात्पर्यं नास्ति, अतः तस्य उपस्थितस्य अर्थस्य अत्र बोधो न भवति इति यदि उच्यते चेत् अग्निना सिञ्चति इत्यत्रापि तथा वक्तुं शक्यते यद् अग्निना सेचने तात्पर्यं नास्ति एव, अपि तु जलेनैव सेचने तात्पर्यं वर्तते।
इदमपि वक्तुं शक्यते कथं वारणं भवति एवञ्च इदमपि पदं शाब्दबोधजनकं स्यात् यतोहि तथा तात्पर्यं वर्तते अग्निः अग्निरूपे अर्थे तात्पर्यं नास्ति पदस्य अपि तु जले तात्पर्यं वर्तते तर्हि तादृश तात्पर्यार्थे तात्पर्यविषयीभूतमर्थमादाय प्रमाणान्तरेण उपस्थितमर्थमादाय इदानीं तद्वाचकं पदं नास्ति यतः तत् प्रमाणान्तरेणैव उपस्थितमित्यपि वक्तव्यम् तर्हि तं पदार्थमादाय यदि शाब्दबोधनिर्वाहः क्रियते तर्हि सर्वत्र आकाङ्क्षादीनामपि अपेक्षा नास्ति सर्वत्र तात्पर्यज्ञानादेव शाब्दबोधः भवेत् यत्किञ्चित् पदमुच्चार्यताम् तत्र तात्पर्यवशादर्थनिर्णयः कर्तुं शक्यते सर्वत्र तर्हि वाचकपदस्यैव अपेक्षा वर्तते इत्यपि गच्छति एवम् अन्यापि सर्वा आकाङ्क्षा योग्यता सन्निधिनां या कारणपरम्परा सर्वापि कल्पिता वर्तते तत्सर्वमपि भज्यते अतः एतादृशस्थले भवता शाब्दोपस्थितिः नास्ति इत्येव अवश्यं वक्तव्यम् तर्हि सर्वत्रैव अध्याहारस्थले अपि तथैव इति अग्रे उच्यते तथा सति अग्निना सिञ्चेत् इत्यादावपि तात्पर्याभावादेव अनन्वयः इति योग्यत्वादीनाम् अपि अपरिग्रहप्रसङ्गात् तस्मात् अन्वयसिद्धौ तात्पर्यं न स्वयं क्वचित् हेतु स्वयं स्वातन्त्र्येण तात्पर्यज्ञानस्य कारणत्वं निराक्रियते नास्त्येव शाब्दबोधः इति न क्वचित् अत्र सर्वत्र नास्ति इति उच्यते सामग्र्यन्तरभावे नियमार्थं वर्ध्यते पुनस्तदपि नियमार्थं तस्य विनियोगः नाम उपयोगः कर्तव्यः तात्पर्यस्य न सर्वत्र शाब्दबोधे स्वातन्त्र्येण तस्य कारणत्वं विनिगमकं तत् प्रमाणं भवतु यथा सैन्धवादिपदे नानार्थकपदस्थले तात्पर्यस्य कारणत्वं तत्र तु उभयत्र शक्तिः वर्तते उभयत्र प्रयोगः दृष्टः वर्तते अतः तत्र तात्पर्यग्राहकं यत् प्रसङ्गादिकं वर्तते तद्वशात् तात्पर्यम् अवबुद्ध्य पश्चात् तस्य तात्पर्यस्य एकतर पक्षपाते एव उपयोगः तस्मात् अन्वयसिद्धौ तात्पर्यं न स्वयं क्वचित् अन्वयार्थं तद् नापेक्षते सामग्र्यन्तरभावे नियमार्थं वर्ध्यते पुनस्तदपि नियमार्थम् इति स्थितिः एवञ्च अन्विताभिधानवादापेक्षया अभिहितान्वयवादे लाघवमस्ति अतः अभिहितान्वयवादस्यैव आदरः कर्तव्यः इति एतत् सिद्धान्तः एवं गत्यन्तराभावात् गुरुणापि समाश्रितः शाब्दानामेव संसर्गः इत्ययं नियमो धुना पूर्वमपि इदमुक्तम् एकः नियमः अयं सिद्ध्यति यत् पदोपस्थाप्यस्यैव अर्थस्य शाब्दबोधे भानं भवति तेन द्वेधोपकारो नस्तत्रैकः पूर्वमीरितः इदम् अयं यः नियमः इदानीं सिद्धः तस्य लाभद्वयं तत्र एकः उपकारः पूर्वं सूचितः यत् तैः आक्षिप्तमासीत् प्रमाणान्तरेण अर्थप्रतिपत्तौ तस्यापि शाब्दबोधे भानं स्यात् यदि पदार्थाः एव अन्वयबोधकाः स्युः इत्यत्र तर्हि तत्र अस्माभिः अनेन नियमेनैव वारणं कृतं यत् सः अर्थः पदोपस्थाप्यो नास्ति इति कृत्वा तस्य अन्वये बोधो न भवति अपरः कः लाभः तेन द्वेधोपकारो नस्तत्रैकः पूर्वमीरितः अपरः कः मानान्तरावबुद्धानां नान्वयः स्यात् इति ईदृशः यः पूर्वमवबुद्धः सः कः इत्युक्तौ मानान्तरावबुद्धानाम् अन्वयः न इति एतादृशः एकः उपकारः पूर्वम् अपरः अन्योपि द्वारमित्यादौ अध्याहारे भविष्यति तत्र समग्रं वाक्यं नैव उच्चारितं वर्तते शाब्दबोधश्च जायमानः दृश्यते तर्हि शाब्दबोधे द्वारमित्युच्यमाने पिधेहि इति पिधानं तेन क्रियमाणं वर्तते इदं पिधानं तेन कथं कृतं शब्दोत्तरमेव इयं क्रिया जाता वर्तते तर्हि अवश्यं तत्र शाब्दबोधे एव जातः शाब्दबोधे जातश्चेत् तर्हि अर्थस्य उपस्थितिः अपेक्षते सा अर्थस्य उपस्थितिः प्रमाणान्तरेणापि स्वीकृत्य अन्विताभिधानवादिभिः उक्तम् अस्माभिस्तु तत्र इदं यद् वर्तते पदोपस्थाप्यत्वादेव तस्य अन्वयः एतैः इष्यते तर्हि तदर्थमपि अयम् उपयोगः भविष्यति शब्दाध्याहारः एव अपेक्षते न तु अर्थाध्याहारः
अन्योपि द्वारमित्यादौ अध्याहारे भविष्यति। शाब्दस्यैवान्वयार्हत्वात् द्वारमाव्रियताम् इति। द्वारम् आव्रियताम् शाब्दस्यैव अन्वयार्हत्वात्, शब्दोपस्थाप्यस्यैव अन्वयः अपेक्षते। अतः पञ्च शब्दाध्याहार एव स्यात् इत्येवं मादृशां मतम्। अतः शब्दाध्याहारः एव पूर्वोक्त नियमात् सिद्ध्यति। गुरुस्त्वावरणार्थस्य तत्राध्याहारम् इच्छति, आवरणार्थस्य अर्थस्य अध्याहारम् इच्छति इत्यर्थः। तत्र इतरान्विते शक्तिवशात् तद्वाचकम् इदं यत् पदं श्रूयमाणं पदं वर्तते तेनैव तत्कार्यस्य निर्वाहो भवति इति कृत्वा संगत्यादिना प्रसंगादिना उपस्थितः अर्थोऽपि तादृशबोधं जनयति। तत्र विषये अग्रे उच्यते बुद्धिसन्निधिमात्रेणाप्यन्वेति इति दुराशयः। एतत् न वक्तव्यम्, यतोहि पूर्वोक्तदोषः भवति। भवता अश्वं गां बधान इत्यत्र अश्वान्वयः वारयितुम् अनेन न शक्यते। तत्र यद्यवलिप्तोऽयं गुरुर्नाद्यैव शिक्ष्यते अर्थाध्याहृति रेवेति तर्हि गर्जिष्यति ध्रुवम्। अतः भवतापि क्वचित् पदाध्याहारः अवश्यं वक्तव्यः अथवा सः नियमः अवश्यं स्वीकर्तव्यः। तर्हि अर्थाध्याहारस्थलेऽपि तादृश एव नियमः भवति। यदि अत्र स्वीक्रियते चेत् तत्रापि दोषः भवति इत्यास्तामेतत्। इदानीं सः विषयः अत्रैव अन्विताभिधानवादस्य अत्रैव उपसंहारं कृत्वा अर्थान्तरे प्रवेशते। उक्तस्तावत् वाक्यार्थज्ञानप्रकारः पदार्थैः क्रियमाणः उक्तः। असन्निकृष्टवाक्यार्थज्ञानञ्च शाब्दम् इत्युक्तम्। असन्निकृष्ट इति पदं तत्र उक्तमासीत्, तस्य कः अर्थः इति इदानीम् उच्यते। अनधिगत अबाधितार्थविषयकं यत् ज्ञानं वाक्यार्थज्ञानं तत्रैव शब्दरूपप्रमाणं भवति। इदमेव आगमः इति च उच्यते। तत्र अनुमाने अन्तर्भावो तस्य यथा न भवति तथा संसाध्य इदम् अग्रे उक्तम् अतिरिक्तप्रमाणतया आगमः अपेक्षते। असन्निकृष्टपदेन च अनुवादानां बाधितार्थानां च वाक्यानाम् अप्रामाण्यम् इदम् अस्माभिर्ज्ञातमस्ति। तच्च शाब्दं द्विविधं पौरुषेयम् अपौरुषेयं च। इदं यत् ज्ञानम् अथवा इदं यत् प्रमाणं तत् वाक्यं कीदृशं द्विविधमिति प्रदर्श्यते। पौरुषेयम् अपौरुषेयं च उभयस्यापि प्रामाण्यं वर्तते। तत्र आप्तवचः पौरुषेयं व्यवहारे प्रत्यहं दृश्यमानं, वेदवचः अपौरुषेयं चोदनारूपः यः शब्दः विधिवाक्यं तस्य अनधिगत अबाधितार्थविषयकत्वात् स्वातन्त्र्येण प्रामाण्यमस्ति। इदानीम् अस्मिन् विषये अपि कश्चन विचारः अस्ति। प्राभाकराणां मते लौकिकवाक्यस्य प्रामाण्यं नास्ति, अनधिगतार्थबोधकत्वरूपं प्रामाण्यं नास्ति। तत् कथमिति इदानीम् अग्रे निरूपितम्। गुरुस्त्वाह वैदिकम् एव शाब्दम् अस्ति। शाब्दमस्ति इत्युक्तौ लोकवेदयोः पदभेदः वर्तते इत्यादिकं न, परन्तु शाब्दमित्यनेन तस्य प्रमाजनकत्वम् अनधिगतार्थविषयकप्रमाजनकत्वं वैदिकशब्दस्य एव वर्तते। लौकिकशब्दस्य लौकिकवाक्यस्य प्रमाजनकत्वं नास्ति। इदं तैः प्रतिषिध्यते। तस्य च कारणमुच्यते। पुरुषवचनानि तु वक्त्रभिप्रायानुमापकान्येव न स्वयमेव वाक्यार्थं बोधयन्ति। पुरुषवचनानि साक्षात् वाक्यार्थबोधकत्वं तेषां नास्ति। कुतः? मध्ये कश्चन व्यापारः वर्तते। कः व्यापारः अस्ति? वक्त्रभिप्राय अनुमापकानि। वक्ता यः वाक्यस्य अस्ति इदानीं सः अन्वितम् अर्थं बोधयितुम् एव, अविसंवादिनम् अर्थं बोधयितुम् एव इदं वाक्यं प्रयुक्तवान् अस्ति इति अनुमानं कृत्वा पश्चात् तस्य अर्थस्य इदं
अन्वयः अवबुध्यते, तावत्पर्यन्तम् अन्वयः नावबुध्यते। शाब्दबोधः एव तस्मात् श्रुताद्वाक्यात् न जायते। किमिदं कारणमस्ति अस्य? तदेव उच्यते अग्रे। वक्त्रभिप्राय अनुमापकान्येव न स्वयमेव वाक्यार्थं बोधयन्ति। वाक्यस्य तस्य स्वयं वाक्यार्थबोधकत्वं नास्ति। कुतः? शङ्काकुण्ठितशक्तित्वात् इदं हेतुतया उपन्यस्यते। किमर्थं? साक्षात् तेन वाक्यार्थबोधः न कार्यते इत्युक्तौ यद्यपि तत्र व्युत्पत्तिसमये शक्त्यादिकम् अवधारितं वर्तते, इतरान्विते शक्ति इत्यादिकं सर्वं वर्तते, तत्र च तस्य बोधजनकत्वमपि दृष्टं, परन्तु अग्रे कश्चन क्लेशः। शङ्काकुण्ठितशक्तित्वात् व्युत्पत्तिसमये सिद्धापि शब्दानां बोधकत्वशक्तिः। व्युत्पत्तिसमये आवापोद्वापादिना व्यापारेण तत्सर्वम् अवबुद्धं, सिद्धापि शब्दानां बोधकशक्तिः व्यभिचारबहुलेषु पौरुषेयवचनेषु तदाशङ्कया कुण्ठिता भवति। शङ्काकुण्ठितशक्तित्वात् नाम शक्तिविषयकं किञ्चित् सन्देहः अप्रामाण्यं च किञ्चित् दृष्टं। कथं दृष्टम् इत्युक्तौ असत्यवादिनः सन्ति प्रायशः, तत्र सर्वाण्यपि वाक्यानि सत्यवाक्यान्येव भवन्ति इति न। बहुत्र इदं दृष्टं, व्यभिचारः बहुत्र दृष्टः वर्तते। तादृशव्यभिचारवशात् तत्र कुण्ठा जायते, सन्देहो जायते। किमिदं वाक्यमनेन यदुच्चिरतं अन्वयबोधकं भवेदेव वा, यथार्थं बोधयति वा? यतोहि बहुत्र व्यभिचारो दृष्टः। तर्हि बोधकशक्तिर्व्यभिचारबहुलेषु पौरुषेयवचनेषु तद् आशङ्कया, व्यभिचार आशङ्कया कुण्ठिता भवति। तर्हि कथं तदग्रे शाब्दबोधस्तु जायमानः दृश्यते, कथम् उपपाद्यते इत्युक्तौ तत्र च अनेन वक्त्रा अमुम् अर्थम् अवबुद्ध्यैव वाक्यं प्रयुक्तम् इति यावत् न अनुमीयते तावत् अन्यथात्वशङ्का न निवर्तते इति वाक्यमुदास्ते एव। प्रथमतः वाक्यश्रवणं जातं, वाक्यश्रवणोत्तरम् इदं पौरुषेयवचः वर्तते इति तु ज्ञानम् अस्ति एव। तर्हि तदा पूर्वो यः व्यभिचारग्रहो जातः वर्तते पूर्वं, तद्वशात् प्रथमतः तस्य वाक्यार्थबोधात् प्राक् किं भवति, अनुमानप्रक्रिया मध्ये एका प्रविष्टा। तत्र इदं वाक्यं यदनेन उच्चरितं वर्तते, इदं वाक्यं समग्रमपि अस्य यः वाक्यार्थः वर्तते तादृश संसर्गम् अवबुद्ध्यैव अनेन प्रयुक्तम् इति अर्थबोधः आदौ अनुमीयते। तदुत्तरं तस्य अर्थबोध अन्वयकाले अनुमानकाले अनुमितौ संसर्गोऽपि विषयो भवति इति कृत्वा पश्चात् सः ज्ञातः अस्ति। एवञ्च तदुत्तरम् अनेन वाक्येन जायमानं यत् ज्ञानं तत् साक्षात् अन्वयबोधात् प्राक् अनुमितिप्रक्रियावेलायाम् अस्य वाक्यस्य यः वाक्यार्थः सः अनुमितिरूपप्रमाणेन अवगतः, पश्चात् इदं वाक्यं तस्य केवलम् अनुवादकं, यः अर्थः अनेन अर्थबोधपुरस्सरमेव अयं वाक्यं प्रयुक्तवान् इति अनुमितिप्रक्रियायाम् अनुमानकाले वाक्यार्थः यः अवबुद्धः तस्य वाक्यार्थस्यैव इदं वाक्यं बोधकमस्ति इति पश्चात् पुनः यदा अवगम्यते तदा वाक्येन अवबोधितः अर्थः अनुवादरूपः। तदा च किं भवति, अनधिगतार्थविषयकत्वं तत्र नायाति, यतोहि अनुमितौ अधिगतः एव अर्थः अनेन वाक्येन उच्यते इति। तत्र च अनेन वक्त्रा अमुम् अर्थम् अवबुद्ध्यैव वाक्यं प्रयुक्तं। यः अर्थः अनेन उच्यमानः वर्तते सः अर्थः अनेन आदौ स्वयं ज्ञातः, यतोहि अर्थं बुद्ध्वैव खलु वाक्यरचना भविष्यति। तर्हि अवबुद्धम् अर्थमेव अयं कथयति, अस्य अर्थावबोधः अयम् अस्ति इत्येतदर्थम् अनुमानप्रक्रिया। अवबुद्ध्यैव वाक्यं प्रयुक्तम् इति यावत् नानुमीयते तावत् अन्यथात्वशङ्का न निवर्तते। किमर्थमिदम् अनुमेयं वर्तते इत्युक्तौ अन्यथात्वशङ्का तिष्ठति, व्यभिचारः पूर्वं दृष्टः वर्तते, अतः अन्यथात्वशङ्का अपनोदनार्थम् इदम् अनुमानम् अवश्यं मध्ये अपेक्षते। अन्यथात्वशङ्का न निवर्तते इति वाक्यम् उदास्ते एव। उदास्ते इत्युक्तौ असमर्थं भवति वाक्यार्थबोधे, यावत्पर्यन्तं
तस्य शङ्काकुण्ठितत्वं वर्तते, शक्तिः तस्य तावत्पर्यन्तं तत् उदास्ते, अपर्यवसन्नमेव तिष्ठति। तथा च तात्पर्यम् अपि नरगिरां तद्बुद्ध्यधीनम् इति वक्तृबुद्ध्यनुमानं विना तात्पर्य अनिश्चयात् अपि वाक्यम् उदास्ते। तात्पर्यम् अपि नरगिरां तद्बुद्ध्यधीनं नाम अयं यमर्थं बोधयितुमिदं वाक्यम् उच्चरितवान् अस्ति, तादृश अर्थावबोधे एव अस्य तात्पर्यं वर्तते। इदमपि ज्ञातव्यं, तदैव अस्य संवादित्वम् आयाति, तदैव अस्य आप्तत्वनिश्चयो भविष्यति। आप्तवाक्यमेव खलु तत्र प्रमाजनकम् अपेक्षितम् अथवा शाब्दबोधजनकम् अपेक्षितम्। तर्हि तात्पर्यानुमानमपि तात्पर्यानुमानमपि अपेक्षते। तर्हि तद्बुद्धि नरगिरां तद्बुद्ध्यधीनम् इत्युक्तौ तात्पर्यं ज्ञानमपि अपेक्षते मध्ये, तात्पर्यबुद्ध्यधीनं वर्तते। तदपि वक्तृबुद्ध्यनुमानं विना तात्पर्य अनिश्चयाद् अपि, यावत् तात्पर्यं न निश्चीयते तावदस्य अर्थज्ञानं न निश्चीयते इति कृत्वा अपर्यवसन्नमेव इदं वाक्यं तिष्ठति। तस्मात् वक्तृधीः तावद् अनुमातव्या प्रथमतः, तदा तस्य अस्मिन्नर्थे तात्पर्यं वर्तते इति ज्ञायते। अस्मिन्नर्थे तात्पर्यवान् एव अयं वाक्यं प्रयुक्तवान् अस्ति इति पश्चादवबोधः भवति। अतः अनुमितिकाले च अवबुद्धत्वात् अनुवादः। तत्र इदानीम् अग्रे प्रक्रिया, अनुवादस्य प्रक्रिया इदानीं निरूप्यते। तत्र नद्याः तीरे फलानि सन्ति इति वाक्ये श्रुते वाक्यमिदं वर्तते। वाक्ये श्रुते पदार्थेषु च पृथक् पृथक् स्मृतेषु इयमपि प्रक्रिया सञ्जाता, पृथक् पृथक् पदार्थोपस्थितिः अनेन कृता। अनुमिनोति इतः परम् अनुमानप्रकारः। एतानि पदानि एतेषां पदार्थानां संसर्गम् अवबुद्ध्यैव प्रयुक्तानि। अनेन नद्याः तीरे फलानि इत्यादि यानि पदानि प्रयुक्तानि वर्तन्ते, तानि एतेषां पदानां यः अर्थः तादृश अर्थम् अवबुद्ध्यैव प्रयुक्तानि। एवञ्च तेषाम् अर्थानां संसर्गम् अवबुद्ध्यैव, अतः पदार्थ संसर्ग विषयकः अस्य बोधः वर्तते इति आदौ अनुमाने साधनीयम्। पदानि पक्षं कृत्वा एतानि पदानि एतेषां पदार्थानां संसर्गम् अवबुद्ध्यैव प्रयुक्तानि। कथम्? आप्तप्रणीतपदत्वात् गाम् आनयेति पदवत्। आप्तप्रणीतपदत्वात्, आप्तप्रणीतपदत्वं तत्र निश्चेतव्यं वर्तते। एवञ्च आप्तप्रणीतपदत्वात् संसर्गावबोधपूर्वक एव अयं वाक्यप्रयोगः वर्तते। एवञ्च वक्तुः पदार्थसंसर्गज्ञानम् अवगन्तुं परिश्रान्तः श्रोता पदार्थसंसर्गरूपं वाक्यार्थम् अपि बलात् लभते इति अनुमेयः एव नरवचस्सु वाक्यार्थः। तत्र पदार्थसंसर्गज्ञानम् अवगन्तुम् अर्थात् वाक्योच्चारणोत्तरं पदार्थसंसर्गस्य वक्तुः ज्ञानम् अस्ति इत्येतदर्थम् अयं प्रयत्नं कृतवान्। तर्हि तादृश ज्ञानम् अवगन्तुं परिश्रान्तः नाम प्रयासं कृतवतः श्रोतुः किं भवति? पदार्थसंसर्गरूपं वाक्यार्थमपि बलात् लभ्यते। यदा साध्ये पदार्थसंसर्गः ज्ञानं स्वीक्रियते साध्यतया, तर्हि पदार्थसंसर्गः अपि तत्र अवगतः एव भवति। अनेन पदार्थसंसर्गरूपं वाक्यार्थमपि बलात् लभते। तर्हि तदा अनुमितिविषयीभूतत्वात् संसर्गज्ञानस्य जातत्वात् तस्य अनधिगतत्वं गतमिदानीम् इति अनुमेयः एव नरवचस्सु वाक्यार्थः। अतः वाक्यार्थः तत्र अनुमेयः वर्तते। अनुमेयत्वात् अनधिगतार्थत्वं गतम्, अनधिगतार्थत्वं गतमिति कृत्वा प्रमाजनकत्वमेव लौकिकवाक्यस्य नास्ति। अनुमेयः एव नरवचस्सु वाक्यार्थः। एवं व्यभिचारभये गलिते वाक्यार्थनिर्णये जाते पुनरभिधत्ते शब्दोऽप्यनुवादतयेति तस्य राद्धान्तः।
एवं व्यभिचारभये गलिते इयं सर्वापि प्रक्रिया किमर्थम् आदृता इत्युक्तौ वाक्यार्थनिर्णयार्थम् आदौ शङ्काकुण्ठित शक्तिः आसीत् वाक्यस्य शङ्का अपनोदनार्थं व्यभिचारभये गलिते नाम तत् अपनोदनार्थम् एवं कृतं तेन वाक्यार्थनिर्णये तदुत्तरं तस्य वाक्यार्थनिर्णयो अनुमितिविषये एव जातः अनुमानकाले एव पुनरभिदत्ते शब्दः तत्परं पुनः अस्य वाक्यस्य श्रुतस्य एवम् अन्वयार्थबोधः भवति इति शब्दः अनुवादतया वर्तते इति कृत्वा अप्रमाणं लौकिकवाक्यस्य अप्रामाण्यम् इति तस्य राद्धान्तः एवञ्च एतावत्पर्यन्तं तैः लौकिकवैदिकपदयोर्मध्ये नाम वाक्ययोर्मध्ये वैदिकस्यैव प्रामाण्यं तत्र तु एतादृशं नास्ति। यदि प्रश्नः अस्ति चेत् कुर्मः अन्यथा अग्रे गच्छामः। अस्तु, यदि प्रश्नाः सन्ति तर्हि प्रष्टुं शक्यन्ते, अन्यथा ग्रूप् मध्ये प्रष्टुं शक्यन्ते। समापयामः। तर्हि श्वः अर्धघण्टात्मकमेव कुर्मः। आचार्यमतपाथोऽधौ बालानपि निनीशतां धीमतां कोऽपि गोपालपोतैवास्तु।